सर्वेभ्यः सर्वाभ्यश्च नमो नमः। शिवानन्दलहर्याः श्लोकः। नालं वा परमोपकारकमिदं त्वेकं पशूनां पते पश्यन् कुक्षिगतां चराचरगणान् बाह्यस्थितान् रक्षितुं सर्वामर्त्य पलायनौषधमती ज्वालाकरं भीकरौ निक्षिप्तं गरलं गले नगिलितं नोद्गीर्णमेव त्वया। हे पशुपते, कुक्षिगतान् बाह्यस्थितांच चराचरगणान् रक्षितुं भवता अतिज्वालाकरम् अग्निसदृशं भीकरं विषं निक्षिप्तं विना भुङ्क्त्वा विना त्यक्त्वा कृतः महान् उपकारः एव भवतः कारुण्यं दयापरत्वं प्रकटीकरोति। भक्तवत्सलं भवन्तं कारुण्यं दर्शितुं नान्यत् दृष्टान्तस्य आवश्यकता नास्ति इति।